सर्वदा सुप्रसन्नम् आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। सभाभ्यः नमः सभायै सभापतिभ्यश्च सर्वेभ्यः शिक्षकेभ्यः पुनः पुनः प्रणम्य अनम्य सादरम् अत्र महत् इदं राष्ट्रं महाराष्ट्रम् अत्र महान् बलः महाबलः इदानीम् एव सत्रं समापितवान्। अहमपि महान् ईशः महेशः अत्र अस्माकं व्यवहारः महत् अस्ति। अस्माकं भारतं महत् भारतम्। एतत् महत् कर्तुं वयं बद्धाः स्मः। एतदर्थम् अस्माकं संस्कृतेन संस्कृतमाध्यमेन संस्कृतस्य शिक्षणम् इति प्रसङ्गे किञ्चित् अत्र वक्तुं भवतां पुरतः उपस्थितः अस्मि। प्रथमं प्रत्येकमपि नाम्ना नमस्कृत्य प्रत्येकस्यापि गुरवे नमस्कृत्य मम गुरुत्वं च स्मृत्वा परस्पर विनियोगः भवतु इति। अर्थात् यथा स्वामी विवेकानन्दः वदति, अध्ययनं नाम प्रत्येकस्यापि मनुष्यस्य अन्तर्निहितशक्तीनां बहिरानयनम्। मेस्सी अपि वदति, गुरुः न शिक्षयति, शिष्यः अधीते। टीचर डजंट टीच, स्टूडेंट लर्न्स। एतत् एव संस्कृतेन अस्माभिः कर्तव्यं। तत्पूर्वम् एकां प्रासङ्गिकतां प्रस्तौमि। अत्र आचार्याः सन्ति, अस्माकं महाबलाचार्याः। तेषां अहं न जानामि, एवमेव कल्पनार्थम् एका पुत्री अस्ति इति चिन्तयामि। एका लघुपुत्री। सर्वेपि पितरः सामान्यतया पुत्रीं विशेषरूपेण अनुरागं प्रदर्शयति कृते। सर्वेपि पुत्रीम् इच्छन्ति, सर्वे पितरः खलु। वयम् अहमपि ममापि एका पुत्री अस्ति। तस्याः जन्मदिनम् आसीत्। तस्याः जन्मदिने बहु प्रीत्या पिता एकं स्वर्णहारं स्वीकृत्य उपायनरूपेण दत्तवान्। पुत्री अतीव सन्तुष्टा अभवत्। मम पिता स्वर्णहारं दत्तवान्। सा कूर्दितवती, अरे स्वर्णहारः प्राप्तः। तस्मिन् दिने तस्मिन् ग्रामे एकः महान् उत्सवः आसीत्। तदानीं सा पुत्री उक्तवती, पिता अहं पितुः आशीर्वादं प्राप्तवती, इदानीं मन्दिरं गत्वा देवस्य आशीर्वादं प्राप्य सर्वम् उत्सवं दृष्ट्वा आगमिष्यामि। पिता आनन्देन प्रेषितवान्। सा स्वसख्या सह सर्वत्र गतवती, मन्दिरे दर्शनं प्राप्तवती, सर्वम् उत्सवं दृष्टवती, सर्वं विस्मृतवती। उत्सवस्य आनन्दम् एतादृशम् आसीत्, सर्वं विस्मृतवती। महान् समयः अभवत्। सखी उक्तवती, अस्तु सम्प्रति वयं गृहं चलावः। अस्तु चलावः। तदानीं सा स्मृतवती, अरे अद्य मम जन्मदिने पित्रा एकं स्वर्णहारं दत्तं, तत् कुत्र अस्ति? पश्यति, स्वर्णहारः नास्ति। तस्याः सम्पूर्णः आनन्दः नष्टः अभवत्। स्वर्णहारः नष्टः। मम पित्रा प्रीत्या स्वर्णहारः दत्तः आसीत्। सा रोदितुम् आरब्धवती। तत्र सहस्राधिकाः जनाः आसन्, तथापि कमपि सा न दृष्टवती। सा रोदितुम् आरब्धवती, मम स्वर्णहारः नष्टः। तस्याः सखी पार्श्वे एव आसीत्। सा उक्तवती, मातु, भवत्याः स्वर्णहारः कञ्चुकस्य अन्तरे एव अस्ति, किञ्चित् निष्कासयतु, लभ्यते। अतीव आनन्दः। स्वर्णहारः अत्रैव अस्ति, मया तु केनापि चोरितः इति चिन्तितम्। एषा परिस्थितिः संस्कृतस्य। संस्कृतं स्वर्णहारः अस्ति। अस्माभिः चिन्तितं वैदेशिकाः आङ्ग्लीयाः आगत्य संस्कृतं नाशितवन्तः,
पोर्चुगीस् जनाः आगत्य संस्कृतं नाशितवन्तः? संस्कृतं केनापि न नाशितं, संस्कृतम् अत्रैव अस्ति, अस्माभिः पुनः द्रष्टव्यं तावदेव। यदि अस्माभिः प्रत्येकेन भारतीयेन यदा अवगम्यते योगस्य भाषा संस्कृतभाषा, योगः कुत्र अस्ति? भारते एव अस्ति। भारतेनैव विश्वाय योगदानं दत्तं खलु। नाट्यम् अत्रैव अस्ति, अस्माभिः न दृश्यते। आरोग्यं कुत्र अस्ति? आयुर्वेदे अस्ति, अस्माभिः आयुर्वेदं न दृश्यते। केवलं गुलिकाः स्वीक्रियन्ते, अय्यो तैलं लेपयामः चेत् गन्धः भवति, गुलिकायां गन्धः नास्ति। परन्तु वयं संस्कृतं न पश्यामः, संस्कृतम् अत्रैव अस्ति। विमानशास्त्रं कुत्र अस्ति? रैट् ब्रदर्स् महोदयस्य नास्ति, अत्रैव अस्ति, वयं न पश्यामः। अहं वेदान्तछात्रः अस्मि। वेदान्तेषु अत्र पश्यामि सर्वत्र शङ्कराचार्याणां वचनानि विराजन्ते। अत्र शङ्कराचार्याः वदन्ति मोक्षः नाम किम्? कः मोक्षः? चत्वारः पुरुषार्थाः, धर्म अर्थ काम मोक्षः। प्रत्येकस्यापि मनुष्यस्य आत्यन्तिकं लक्ष्यं भवति मोक्षसाधनं। मोक्षः नाम कः? मोक्षः नाम प्राप्तस्यैव प्राप्तिः मोक्षः। अर्थात् वयं सर्वे मुक्ताः एव। वयं सर्वे जानीमः सहस्राधिकेषु जन्मेषु कृतस्य उत्तमकार्यस्य फलमेव इदं मानुषं जन्म। मानुषे जन्म अर्थात् प्रत्येकः अपि अत्र उपविष्टः उत्तमं कार्यं बहुषु जन्मसु कृतवान् अस्ति। अतः मनुष्यत्वं मुमुक्षुत्वं, मनुष्ये मुमुक्षुत्वं स्यात्। मोक्षः कथं प्राप्यते नाम यत्र बन्धात् निवृत्तः भवति तदानीमेव मोक्षः। मोक्षः नाम प्रकोष्ठात् प्रकोष्ठं गमनमिव, एकस्मात् लोकात् अन्यस्मिन् लोके गमनं नास्ति। अर्थात् वयं मुक्ताः एव स्मः, परन्तु न जानीमः यदा बन्धनात् विमुक्ताः, बन्धनात् मुक्तिरेव मोक्षः अस्ति। यथा दर्पणः अस्ति, दर्पणे मुखं न दृश्यते, दर्पणस्य कार्यं प्रतिबिम्बदर्शनं, परन्तु दर्पणे मलिनं धूलिः, बहु धूलिः अस्ति। धूल्याः निवारणं यदा कुर्मः तदानीं स्वयमेव प्रतिबिम्बं सुन्दरं दृश्यते। प्रतिबिम्बं कीदृशं भवति? यदि हसति चेत् प्रतिबिम्बं हसति, यदि रोदिति प्रतिबिम्बं रोदिति। अत एव वयम् अपि यदा संस्कृतज्ञः प्रथमम् अस्माभिः प्रत्येकेनापि संस्कृतशिक्षणेन शिक्षकेन मनसि ध्यातव्यम्। अहं भारतीयतां पाठयामि। बहुषु अहमपि अध्यापकः एव अस्मि। अस्मासु किम् अस्ति? आङ्ग्लशिक्षकः श्रेष्ठः, गणितशिक्षकः श्रेष्ठः, भाषायां श्रेष्ठता नास्ति, अध्यापने श्रेष्ठता अस्ति। यथा समयं प्रत्येकस्यापि महत्त्वं विद्यते। अर्थात् अस्माकं मतस्य मूल्यं कदा ज्ञायते? यदा निर्वाचनम् आगच्छति तदानीमेव मतस्य मूल्यं ज्ञायते। यदि निर्वाचनमेव नास्ति, मतस्य मूल्यमेव नास्ति। यदा निर्वाचनसमयः आगच्छति, अर्थात् अस्माकम् अपि वचने शक्तिः अस्ति। वयं सर्वे जानीमः शब्दे शक्तिः। शब्दे शक्तिः संस्कृते विशेषरूपेण ज्ञायते एव। प्रत्येकम् अमन्त्रमक्षरं नास्ति मूलमनौषधम्। अयोग्यः पुरुषो नास्ति, योजकस्तत्र दुर्लभः। वयं सर्वे जानीमः कः योजकः? वयमेव योजकाः। चाणक्यः वदति यो यत्र कुशलः तं तत्र निवेशयेत्। अर्थात् यस्य कुशलता यत्र अस्ति, अस्माभिः पूर्वकालात् आरभ्य संस्कृतशिक्षकः नाम कः?
यः रामायणस्य कथां वदति सः संस्कृतशिक्षकः, यः महाभारतस्य कथां वदति सः संस्कृतशिक्षकः, यः छात्रेभ्यः केवलं कथां श्रावयति सः एव संस्कृतशिक्षकः इति अस्माभिः मुद्रितम् अस्ति समाजस्य मनसु। एषा भावना अनुवर्तते एव। एतस्य अनुवर्तनस्य कर्तनम् अस्माभिः कर्तव्यम् अस्ति। अत्र संस्कृतम् इति शब्दः एव वदति सम्यक् कृतं संस्कृतं। यदि वयम् एतत् सम्यक् कृतम् अस्माकं कार्यं सम्यक् करिष्यामः एतत् संस्कृतं भवति। यदि वयम् एतत् कार्यं सम्यक् न कुर्मः तर्हि एतत् असंस्कृतं भविष्यति। एतस्य नाम संस्कृतं वा असंस्कृतं वा कुसंस्कृतं वा यदा भवन्तः जानन्ति मीमांसायां वदन्ति कर्ता कर्ता कर्तुम् अकर्तुम् अन्यथा कर्तुं च समर्थः भवति। किमपि कार्यमस्ति, एकं पुस्तकम् आनेतव्यम्, एकस्मै छात्राय वदन्ति पुस्तकम् आनयतु। सः सुशिष्यः चेत् भवतां पुस्तकं यद्यपि शतेषु पुस्तकेषु सत्स्वपि तत् अन्विष्य आनयति, तत् भवति संस्कृतम्। यदि भवन्तं न इच्छति चेत् पुस्तकम् आनयतु इति वदति चेत् अन्यस्य कस्यचित् मस्तकम् आनयति, तत् किं भवति? असंस्कृतं कुसंस्कृतं भवति। सः किं करोति? अन्यथा करोति। यदि सः रुष्टः चेत् न आनयति, कर्तुम् अकर्तुम् अन्यथा कर्तुं च कर्ता समर्थः भवति। वयं सर्वेपि कर्तारः, संस्कृतस्य कर्तारः। अत्र संस्कृते किं नास्ति? यदि अस्ति तदन्यत्र, यन्नेहास्ति न तत् क्वचित्। अत्र सर्वमस्ति, वक्तुं सुलभम् अस्ति। परन्तु अधुना किं समाजे किं पृच्छन्ति? भवतां समीपे किमस्ति? मम पिता पुस्तकस्तात् या विद्या परहस्ते च यद्धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनं। मम पिता तादृशः, मम पितामहः तादृशः, भवान् कीदृशः इति पृच्छन्ति। तस्मात् अहं किम् इति न वदामि, अहं किम् इति भवान् जानीतु इति यदा वयं कुर्मः तदानीं रुचिः उत्पन्ना भवति। प्रत्येकः अपि बालकः यः विद्यालयं प्रविशति सः कुशलः एव भवितुं प्रविशति। कोऽपि मूर्खः भवितुं विद्यालयं न प्रविशति। तस्य बुद्ध्याः तीक्ष्णता सम्पादनम् अस्माकं दायित्वम् अस्ति। तदर्थं वयं जानीमः, उत्तमः श्लोकः अस्ति, शुश्रूषा श्रवणं चैव ग्रहणं धारणं तथा ऊहापोहार्थविज्ञानं तत्त्वज्ञानं च धीगुणाः। धीः नाम बुद्धिः। बुद्धेः विकासः कथं करणीयः? अस्माभिः संस्कृतशिक्षकैः किं कर्तुं शक्यते नाम प्रथमं तावत् शुश्रूषायाः उत्पादनं करणीयम्। श्रोतुम् इच्छा शुश्रूषा। प्रत्येकः अपि संस्कृतं वा अहं शृणोमि। कक्षायां यदा संस्कृतं प्रचलति मम विद्यालये, यदा विशेषरूपेण प्राचार्यः बहिः गच्छति, अहं छात्रान् वदामि श्लोकं गायन्तु मम विद्यालये। यदा छात्राः श्लोकं गायन्ति प्राचार्य निमेषद्वयं स्थित्वा श्रुत्वा आनन्दितो भूत्वा गच्छति। अर्थात् वयं भारतीयाः जानीमः अतिथिदेवो भव। यः केवलम् अस्माकं गृहं प्रति एकदिनं वा दिनद्वयं वा आगच्छति सः सन्तुष्टः स्यात्, सः अतीव आनन्देन इतः गच्छेत्। तस्य कीदृशं वयम् अस्माकं गृहे अस्माकं निमित्तं किमपि नास्ति चेदपि अतिथये सर्वं दद्मः, अस्माकं सुखशय्यां दद्मः, अतीव रुचिकरं भोजनं यच्छामः। सः केवलं दिनम् वा दिनद्वयं वा अस्माकं गृहम् आगच्छति। परन्तु एकः छात्रः यः अस्माकं गृहम् आगत्य गच्छति आजीवनम् अस्मान् स्मरिष्यति। तस्मै वयं किं न कुर्यामः? अतः
प्रत्येकः छात्रः स्वस्य जीवने कदापि संस्कृतशिक्षकं न विस्मरेत्। तादृशं व्यवहारं कल्पयितुं भगवान् देवः अस्माकं कृते शक्तिं दत्तवान्। अतः वयं किमपि वस्तुं दद्मः न आवश्यकता, धनं दद्मः न आवश्यकता। 40 निमेषाः यावत् अस्माभिः सह यदा भवति सः चिन्तयेत् अद्यतनदिनस्य एते 40 निमेषाः अतीव आनन्दप्रदाः निमेषाः। यदा छात्रः चिन्तयति तद्दिनं सुदिनं भवति। सः अध्यापकः सुसंस्कृतः भवति, सः शिष्यः सुशिष्यः भविष्यति। अर्थात् यथा किमस्ति, शिष्यादिच्छेत् पराजयम् इति अस्माकं परम्परा अस्ति। प्रत्येकः अपि गुरुः, अहं तदेव वदामि, प्रत्येकः पिता किं चिन्तयति, मम पुत्रः मत्तः अपि उत्तमं जीवनं यापयेत्। वयमपि चिन्तयामः यत् प्रत्येकः शिष्यः उत्तमान् अङ्कान् प्राप्नुयात्, उत्तमं व्यवहारं कुर्यात्, सर्वं मिलित्वा तस्य सर्वाङ्गीणविकासः भवेत्। अर्थात् शिष्यस्य यः हितं चिन्तयति, शङ्कराचार्याः वदन्ति कः गुरुः इति। प्रश्नोत्तररत्नमालिकायां शङ्कराचार्याणां वचनमस्ति, कः गुरुः इति प्रश्नः। अधिगततत्त्वः शिष्यहिताय उद्यतः सततम्। अर्थात् सः प्रथमम् अधीतः भवेत्। सर्वेपि विद्वांसः उत्तमशिक्षकाः न सन्ति खलु। सचिन् तेण्डुल्कर् विश्वमान्यः अस्ति, परन्तु सः स्वस्य पुत्रं शिष्यत्वेन विश्वमान्यं कर्तुं न शक्नोत्। यतोहि शिक्षके सः गुणः भवेत्। श्लिष्टा क्रिया कस्यचिदात्मसंस्था, सङ्क्रान्तिरन्यस्य विशेषयुक्ता, यत्रोभयं तत्र सशिक्षकाणां धुरिप्रतिष्ठापयितव्य एव इति कालिदासः वदति। अर्थात् शिक्षकस्य उत्तमः गुणः नाम शिक्षकस्य गुणं यदा शिष्यः अनुपालयति सः अतीव उत्तमः शिक्षकः। अर्थात् यद्यपि यः शिष्यः अस्ति सः चिन्तयति अस्माकं गुरवः यथा सन्ति तथा अहं भवेयम्। अर्थात् गुरोः गुणान् स्वयम् आयति। एषः एव क्रमः आसीत्। शिक्षणपद्धतिः इति अस्ति। अद्य मम विषयः अस्ति शिक्षणपद्धतयः इति। अर्थात् भारतस्य वयं गुरुकुलपद्धत्या वयं विश्वगुरुत्वं सम्पन्नाः। अर्थात् गुरुकुलपद्धतिः नाम आदर्शपद्धतिः आसीत्। तत्र गुरुः नाम किं, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव। अर्थात् दृश्यमानं किमपि किञ्चित् विशिष्टं तत् गुरुस्थानं अत्यन्तगौरवप्रदम्। तादृशः एव गुरुः यः आदर्शभूतः अस्ति सः एव शिष्यान् शिक्षयितुं समर्थः इति वैदिकपद्धतिः आसीत्। अर्थात् गुरुः यथेष्टं शिष्यं परीक्षते स्म, सः परिसेवां करोति स्म, तदानीमेव तं शिक्षयति स्म। परन्तु सा पद्धतिः अद्य किम् अस्माभिः अनुकर्तुं शक्या? न शक्या। यतोहि समाजेपि तादृशं गौरवं नास्ति, शिष्याणां समीपे तादृशः समयः नास्ति, गुरोः समीपे केवलं सेवा स्वीकरणस्य समयः नास्ति। भवद्भिः सिलेबस् समाप्तं करणीयं, प्रश्नपत्रं निर्माणं, तत्र परीक्षां कर्तव्यं, समये समये नोट्स् दर्शनं कर्तव्यं। तत् अतिरिच्य विद्यालयस्य सर्वाणि कार्याणि अस्माभिरेव करणीयानि। तदर्थम् अन्यः कोऽपि नास्ति। परन्तु तत् आदर्शवाचनम्, आदर्शपद्धतिः या गुरुकुलपद्धतिः आसीत् तद् भवतु न, तद् उत्तममेव। पुराणमित्येव न साधु सर्वं न चापि काव्यं नवमित्यवद्यं सन्तः परीक्षाण्यतरत् वेदन्ते मूढः परप्रत्ययनियतिः। यथा देशः
तथा वेषः भवति। एवम् अस्माभिः यथा कालं शिक्षकैः भवितव्यम् अस्ति। तदनन्तरम् आगतं, भवन्तः सर्वे जानन्ति एव, प्रकृतिवादः इति आगतः। प्रकृतिवादे किमासीत् भवन्तः सर्वे जानन्ति एव, टागोर् महोदयेन प्रकृतिवादः आरब्धः। प्रकृत्या एव मानवः शिक्षितः भवति। यथा जन्मना यदा शिशुः जायते तस्मै कोऽपि न वदति भवान् इदानीं गत्वा क्षीरं पिबतु इति। सः स्वयं मातुः स्तन्यं पिबति। तत् प्रकृत्या एव शिक्षितः भवति खलु। यत् कोऽपि भवन्तं ताडयति चेत् कोऽपि न शिक्षयति, तम् एवं पश्यतु इति। क्रोधः प्रकृत्या आगच्छति। कोऽपि उपकारं करोति चेत् धन्यवादः इति वयं प्रकृत्या एव वदामः, कोऽपि न पाठयति। प्रकृत्या एव वयं शिक्षिताः भवामः। अतः अध्यापनस्यापि आवश्यकता नास्ति। यस्य पिपासा अस्ति सः स्वयमेव जलं पिबति इति वर्तते। प्रकृतिवादेन तत्र टागोर् महोदयेन तत्र विश्वविद्यालयः अपि स्थापितः। यस्य अध्ययनार्थम् इच्छा अस्ति तदर्थमेव उक्तं विद्यार्थी नाम कः अर्थः विद्यार्थी नाम विद्याम् अर्थी। छात्रः स्वयम् आगत्य गुरु मां पाठयतु, अद्य किमपि पाठयतु इति पृच्छति चेत् सः विद्यार्थी भवति। परन्तु केवलं नामार्थं वयं लिखामः एषः विद्यार्थी, कोऽपि विद्यार्थी नास्ति। कोऽपि आगत्य पाठयति इति न पृच्छति। कक्षायां गत्वा अद्य पाठयामि वा अथवा चलनचित्रं दर्शयामि वा इति पृच्छामि। सर्वेपि कक्षाः स्मार्ट् कक्षाः सन्ति। प्रत्येकस्यां कक्षायां दूरदर्शनमस्ति। चलनचित्रं दर्शयामि वा पाठयामि वा चेत् सर्वे चलनचित्रमेव दर्शयतु। विद्यार्थी नास्ति, अद्य केवलम् अङ्कार्थिनः सन्ति। अङ्कं ददातु इति सर्वे पृच्छन्ति। विद्यां ददातु इति कोऽपि न पृच्छति। न कोऽपि छात्रः अपि अस्ति। छात्रः नाम छादयति गुरोः दोषान्। यथा छत्रं वृष्टेः अस्मान् छादयति, वृष्टिः यथा न पतेत्, तथा शिष्यः किं कुर्यात्, गुरोः दोषान् छादयेत्, सः एव छात्रः भवति। परन्तु सर्वेपि बालकाः किं, सः अध्यापकः एवं करोति, एषः अध्यापकः एवं करोति इत्येव कुर्वन्ति। गुरोः दोषान् कोऽपि न छादयति। एतस्मिन् सन्दर्भे अस्माकं दायित्वम् इतोपि अधिकम् अस्ति। आधुनिकाः छात्राः, आधुनिकाः शिक्षकाः, आधुनिकसमयः अस्ति। अस्माभिः आधुनिकः पद्धतिः अपि अवगन्तव्या अस्ति। तत् किं कुर्मः, अस्माकं कृते यथा रामायणादिषु धनुः प्रदाय साम्प्रतिकयुद्धे युध्यतु इति वदति चेत् कथं सिद्ध्यति। इदानीं सर्वे बाम्बर् अस्ति, राकेट् लाञ्चर् अस्ति सर्वेषां समीपे खलु। अस्माकं समीपे किमस्ति, केवलं त्रिशूलम् अस्ति, धनुः अस्ति। कथं युध्यताम्। यथा कालः तथा परिवर्तनम् अस्मासु अपि भवेत्। अर्थात् एतदेव परिवर्तनम्। अर्थात् यथा समये समाजः परिवर्तते तथा वयं यदि परिवर्तनं प्राप्नुमः तदानीम् एव सर्वैः सह भवामः। वयं सर्वे जानीमः टैटानिक् अतीव प्रसिद्धा गटीयन्त्र निर्मातृसंस्था आसीत्। अद्य दृश्यते वा, न दृश्यते। फिलिप्स्, सर्वेषां गृहे फिलिप्स् एव रेडियो आसीत् खलु। अद्य फिलिप्स् दृश्यते वा, न दृश्यते। टैटान् अपि नास्ति। प्रत्येकस्मिन् विवाहे टैटान् HMT एव घटी दातव्या आसीत्। अद्य सर्वे स्मार्ट् वाच् धारयन्ति। कस्यापि हस्ते टैटान् नास्ति, कस्यापि हस्ते HMT घटी अपि नास्ति। यथा समयः परिवर्तते अस्माभिः अपि परिवर्तते। एताः संस्थाः परिवर्तनं न अङ्गीकृतवन्तः, अतः एव एते नष्टाः। अर्थात् इदानीम् अत्र धावने न सन्ति इति वयं जानीमः। यः परिवर्तते, यथा भगवद्गीतायां कृष्णः वदति, परिवर्तनम् एकमेव सत्यं। सर्वमपि परिवर्तते लोके, केवलं परिवर्तनमेव सत्यम्। अद्य यदस्ति तत् श्वः न भविष्यति।
वयं तदर्थं शिक्षिताः। वयं पश्यन्तु, यदा वयं पठन्तः आस्म तदानीं कोऽपि न चिन्तितवान् स्मार्ट् बोर्ड् आगमिष्यति इति। अस्माकम् अध्यापनसमये BEd समये अपि कृष्णफलकं दर्शयन्ति स्म, सुधाखण्डं यच्छन्ति स्म, मार्जनीं उत्तमः अध्यापकः मार्जनीं वामहस्ते स्थापयेत्, सुधाखण्डं दक्षिणहस्ते स्थापयेत्। यदि मार्जनी दक्षिणहस्ते सः उत्तमः। इदानीं मार्जनी एव नास्ति, सुधाखण्डः अपि नास्ति, कृष्णफलकमपि नास्ति। परिवर्तते। एतस्मिन् काले अस्माभिः, भवतां महान् समयः अस्ति, केवलं 15 निमेषेषु अहं समापयामि, कस्यापि बुभुक्षां न वर्धयामि, चिन्ता नास्ति। अहमपि जानामि बुभुक्षितैः व्याकरणं न भुज्यते, अतः अस्माभिः बुभुक्षितैः न भाव्यम्। यतोहि सद्विद्या यदि का चिन्ता वराकोदरपूरणे, अस्माभिः सद्विद्या प्राप्ता अस्ति, या विद्या सा विमुच्यते। यदि शुकोप्यशनमाप्नोति राम रामेति च ब्रुवन्। एकः सामान्यः शुकः वर्णद्वयम् एव पठति, सः राम इति वदति। मन्दिरेषु पश्यामः, कस्यचित् राम इति वदति चेत् सर्वे बहुविधानि फलानि यच्छन्ति। शुकोप्यशनमाप्नोति राम रामेति च ब्रुवन्। अस्माभिः एतादृशी विद्या प्राप्ता अस्ति, सद्विद्या। कस्यापि उदरनिमित्तं क्लेशः नास्ति, न भवेच्च। परन्तु यथा उच्यते सत्यं, वेदान्तेषु सत्यं भवन्तः सर्वे जानन्ति। सत्यं नाम किम्? सत्यं त्रिविधं सत्यम् अस्ति, जानन्ति वा? वयं केवलं वदामः सत्यं सत्यम् असत्यं, परन्तु सत्यं त्रिविधं सत्यम् अस्ति। प्रथमं भवति प्रातिभासिकं सत्यम्। अर्थात् यदा वयं स्वप्नं पश्यामः, स्वप्ने अहं राजा अस्मि, अहं मन्त्री अस्मि, एतादृशं गच्छामि, सर्वे प्रजाः मां प्रणमन्ति। भवन्तः कथां जानन्ति एव, सः भिक्षुकः स्वस्य अन्नं पादेन ताडितवान्, परन्तु सः पश्यति स्म महाराजस्य पुत्री मया सह विवाहिता अस्ति इति। स्वप्नं पश्यति, सः किं चिन्तयति? स्वप्नं सत्यमित्येव चिन्तयति। यदा पादप्रहारेण सम्पूर्णं भक्ष्यं स्वस्य उपरि पतितं नागदन्तात्, तदानीं जागर्ति, अरे अहं राजा नास्मि, भिक्षुकः अस्मि। सत्यम् असत्यम् अभवत्, यतः तत् सत्यं प्रातिभासिकं सत्यम् आसीत् खलु। प्रथमवारं मां यदा दृष्टवान् कश्चन अदृष्टपूर्वः जनः, यदा वयं प्रथमवारं पश्यामः, महान् अस्ति, कश्चन भवति स्म श्रुधारि एवम्, अरे एषः ताडयति एव खलु, दृष्ट्वैव वयं। परन्तु अनन्तरं तेन सह यदा व्यवहारं कुर्मः, अतीव सज्जनः, ओ एषः दुष्टः इति चिन्तितवान्, परन्तु एषः अपि सज्जनः अस्ति इति अनन्तरं कुर्मः। एतत् किमस्ति? प्रातिभासिकं सत्यं नष्टं, व्यावहारिकं सत्यम् आगतम्। इदानीं तेन सह रैल्याने यदा गच्छामः, तेन प्रथमं सम्भाषणमेव नास्ति, अनन्तरं किञ्चित् यदा यात्रा वर्तते, किञ्चित् परिचयः भवति, तदनन्तरं एषः अपि उत्तमः अस्ति, सः उत्तमः, बहु किञ्चित् रोटिकां स्वीकरोतु, सः वदति अहं फलानि आनीतवान्, भवान् अपि फलानि, बहु विनिमयः भवति। भवतः ग्रामः कुतः? एवं, मम परिवारः एतादृशः, भवतः परिवारः एतादृशः। इदानीं सत्यं किमस्ति? व्यावहारिकं सत्यम् अस्ति। अस्माकं यात्रा प्रचलति, यदा यात्रा सम्पन्ना, भवन्तः सर्वे स्वस्य गृहं गच्छति, सः तस्य गृहं गच्छति, सः कः इति एतावती वार्तालापः कृतः, परन्तु इदानीं सर्वं विस्मृतं, यतोहि व्यवहारः समाप्तः। यदा व्यवहारः समाप्तः, व्यावहारिकं सत्यं समाप्तम्। एषः प्रपञ्चः व्यावहारिकः प्रपञ्चः अस्ति।
व्यावहारिके प्रपञ्चे व्यावहारिकसत्यत्वम् एव भवति। यावत्पर्यन्तं वयं कार्यं कुर्मः तावत्पर्यन्तं सः प्राचार्यः, अहं शिक्षकः। यदा निवृत्तः भवेत्, हरि ओम्, तदानीं भयं नास्ति खलु। यावत्पर्यन्तं व्यवहारः अस्ति तावत्पर्यन्तम् एव अत्र सम्बन्धाः भवन्ति। यदा व्यवहारः समाप्तः सत्यत्वं समाप्तं। तत्र किं नाम सत्यत्वं नास्ति। प्राचार्यं दृष्ट्वा भीतिः, अरे अद्य 5 निमेषः विलम्बः अभवत्, सः किं वदति इति। मध्याह्ने पश्यन्तु, प्रातः या भीतिः आसीत् मध्याह्ने न भवति, यतः व्यवहारः समाप्तः, सत्यता मिथ्यता सर्वं समाप्तम्। आत्यन्तिकम् अस्ति सत्यं। तत् आत्यन्तिकं सत्यं यत् अस्ति तत् केवलं संस्कृतं शिक्षयति। अर्थात् एषः व्यवहारः, एषः अस्माकं देशः, अहम् अत्र जाने, कोऽहं कुतः आयातः, का मे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम्। एवं यदा वयम् आत्यन्तिकं सुखम् इच्छामः, अस्माकं छात्रेभ्यः अहम् एकमेव वाक्यं वदामि सर्वदा, भवान् गणितं शिक्षते, विज्ञानं शिक्षते, एतत् सर्वं भवते जीविकां प्रयच्छन्ति। गणितशिक्षा, विज्ञानशिक्षा किं शिक्षयति? केवलं जीविकां शिक्षयति। परन्तु यदि भवान् जीवनं शिक्षितुम् इच्छति तर्हि संस्कृतं पठ। यदि जीवनं किम् इति ज्ञातुम् इच्छति चेत् संस्कृतं पठ। जीविकार्थम् अहं लक्ष्यमितं अर्जयेयम् इति अस्ति, गणितं पठतु। 2 लक्षम् अर्जयेयं, विज्ञानं पठतु, चिन्ता नास्ति। केवलं जीविकाम् एव यच्छन्ति। यदि जीवनम् आवश्यकं तर्हि संस्कृतं पठ्यताम्। तर्हि संस्कृतं पठनीयं। सर्वेषाम् अपि एका एव शङ्का भवति, अहं संस्कृतं न जानामि, अहं संस्कृतं न जानामि, कथं पठामि? वयं सर्वे जानीमः एव, शाखाछन्द्रमसन्न्यायः। शाखाछन्द्रमस सर्वेपि मातरः सन्ति। यदा लघुशिशुः भवति, भोजनं न खादति, तदानीं माता पुत्रं स्वीकृत्य चन्दमामां पश्यतु इति दर्शयन्ति। कथं? सः न जानाति, भूमिं प्रत्येव इदानीम् आगतवान्, चन्दमामां कथं जानाति सः? माता दर्शयति, पश्यतु तत्र वृक्षः अस्ति। ज्ञातात् अज्ञातं प्रति वृक्षः ज्ञायते। वृक्षस्य शाखा अस्ति, शाखायाः उपरि चन्द्रमा अस्ति। तस्य उद्देश्यं किम् आसीत्? वृक्षदर्शनम् उद्देश्यः नास्ति, चन्द्रमादर्शनम् अस्ति। शाखाछन्द्रमसन्न्यायेन शाखां बोधयित्वा तदनन्तरं चन्द्रमसः एव दर्शनं भवेत्। एतादृशः संस्कृत अध्यापकः भवेत्। एतदर्थम् अस्माकं पूर्वजैः अवगतः एका पद्धतिः अस्ति, यत् अनुवादपद्धतिः। यदि संस्कृतं न जानाति, भवान् किं जानाति? मराठीं जानामि, मा जानाओ, मा जानाओ। पश्यतु, तत्र नाम इति यदि अस्ति तत् नाम, माजा मम, मम नाम, संस्कृतमेव अस्ति। माजा नाम इति मराठी चिन्तयति, तत् संस्कृतं वदति चेत् मम नाम। एतावत् सुलभं? यत् लिखति तत्रैव। अन्ये मम छात्राः केचन वदति, यत्र विसर्गम् अनुस्वारं स्थापयतु संस्कृतं भविष्यति खलु। यद्यपि न जानाति, कथञ्चित् उत्तीर्णता प्राप्तव्या, सर्वं मराठी मध्ये एव लिखतु, अनुस्वारं लिखतु, विसर्गं लिखतु, संस्कृतं भविष्यति। चिन्ता नास्ति, चिन्ता नास्ति। यथा पिता पुत्रस्य सर्वान् दोषान् अवगच्छति। वयं तु गणितज्ञाः न, एकं स्टेप् मिस् भवति चेत् भवतः जन्म निरर्थकम् इति न वदामः। अर्थात् यद्यपि दोषं करोति चिन्ता नास्ति, यतः सः प्रयत्नं करोति, सः
प्रयत्नं कुर्वन् अस्ति, अद्य किञ्चित् प्रयत्नं करोति, श्वः अवश्यं सः आदेश्यते खलु। प्रायः सर्वेपि मां पुररीकृत्य वदामि, वयं सर्वे संस्कृतं तदर्थं पठितवन्तः यतः अन्यत् पठितुम् अस्माकम् आर्थिकी परिस्थितिः सम्यक् नासीत् खलु, अथवा अन्यत्र गन्तुम् अक्षमाः अत्र आगताः, परन्तु अस्माकम् अन्तः शिक्षा आसीत्। सा शिक्षा आसीत् इत्यतः एव वयमद्य शिक्षकाः स्मः खलु। अस्माकं सम्पूर्णकक्षायाम् अहमेव प्रथमकक्षा आरभ्य MA कक्षापर्यन्तं कोऽपि अस्ति वा? कोऽपि नास्ति। प्रथमकक्षायाम् अतिसामान्यः अहं, दशमी कक्षायां दशसु वा आगतवान्, परन्तु अन्येपि मां विहाय अन्ये गताः ते सामान्याः एव सन्ति। तदग्रे प्रविश्य यदा अन्तर्निहितशक्तिः बहिरागता, सा विद्या एव अस्मान् विमुच्यते। एतस्मात् संस्कृतस्य अध्ययनम् एतदर्थं करणीयम् इति छात्राय सम्यक् प्रबोधयामः। तदर्थम् अस्माभिः अनुवादपद्धतिः स्वीकृता। अनुवादपद्धतिः शाखाचन्द्रमसन्यायेन भवेत्। केवल यदा सः चन्द्रम् अवगच्छति तदानीं वृक्षस्य आवश्यकता नास्ति। अन्यामेकां कथां श्रावयामि। महोदयस्य गृहं प्रति गच्छामि अहं। महोदयस्य गृहं कुत्र अस्ति? तत्र वीथ्यां गच्छति। महोदयस्य गृहं कुत्र इति पृच्छामि। अहं पथिकः अस्मि, कुत्र अस्ति इति न जानामि। कश्चित् पथिकः वदति, ओ तत् गृहं पश्यतु यत्र काकः उपविष्टः अस्ति, तत् गृहं महोदयस्य इति। अहं किं पश्यामि? गृहं न पश्यामि, केवलं काकं पश्यामि। यथा यथा अहम् अग्रे चलामि, काकः अपि अग्रे चलति। मया केवलं काकः दृष्टः, गृहं न दृष्टं। वस्तुतः मया किं करणीयं? गृहं द्रष्टव्यं, काकः न द्रष्टव्यः। अनुवादपद्धतिः अपि एतादृशी एव। तावत् पर्यन्तम् अनुवादं कुर्यात् यावत् संस्कृतं न अध्येति। संस्कृतम् अधीतं तथापि अहम् अनुवादमेव करोमि चेत् तत्र रसवत्तता नास्ति खलु। भवन्तः सर्वे जानन्ति, अस्माकम् अन्या पद्धतिः अस्ति क्रीडापद्धतिः इति। विशेषतया वयं सम्भाषणशिबिरेषु क्रीडापद्धत्या कुर्मः। यदि कश्चित् किमपि षष्ठीविभक्तिं ज्ञातुं न शक्नोति, रामस्य इति वदामः, किं भवति? तस्मै एकं गानं गायामः। मङ्गलूरुमुकुन्दः काशीं गच्छति। सर्वे जानन्ति खलु, मुकुन्दस्य पत्नी काशीं गच्छति। अत्र किं गानं शृणोति, षष्ठीविभक्तिं जानाति सः। अर्थात् गानस्य उद्देश्यं षष्ठीविभक्त्याः बोधनम् अस्ति। एवम् अस्माभिः अनुवादपद्धतिः तावत् स्वीकार्या अस्ति। किमुच्यते? सर्वदा उच्यते, कार्यान्ते उपाध्यायश्च वैद्यश्च कार्यान्ते निष्प्रयोजकौ। यदा तावत्पर्यन्तं कार्यं प्रचलति तावत्पर्यन्तं तस्य महत्ता अस्ति। अनुवादपद्धत्याः त्यागः कृतः। बाल्यक्रीडापद्धतिः अस्ति। अर्थात् LKG मध्ये प्रथमदिने मैडम किं टीचर् तत्र किं पाठयति? किं? रेखां लिखतु, केवलं रेखां लिखतु। स्टैंडिंग लाइन, स्लीपिंग लाइन, स्लैंटिंग लाइन, एतावदेव होमवर्क। मम पुत्री प्रथमकक्षायां पठति, पुत्रः षष्ठीकक्षा, एतावदेव होमवर्क वा? केवलं स्टैंडिंग लाइन, स्लीपिंग लाइन। सः चिन्तयति षष्ठकक्षायाः यत् गृहकार्यं तत् महत् अस्ति, परन्तु सः न जानाति सः अपि LKG मध्ये तदेव कृतवान् खलु। परन्तु षष्ठकक्षायां यः अस्ति तस्मै LKG होमवर्क लघु दृश्यते, परन्तु अहमपि चिन्तयामि षष्ठकक्षायाम् एतावदेव गृह पिता न जानाति, मैडम एतावत् दत्तवान्। अरे तत् अल्पं, परन्तु तस्मै तत् बहु अस्ति खलु। पिपीलिकायाः भारः पिपीलिकायै महान् भवति, गजस्य भारः गजाय महान् भवति
खलु यस्य भारः सः एव न जानाति। अरे एवं वा महाराष्ट्रे कार्यकरणं बहु सुलभं, यः न करोति सः वदति, परन्तु यः करोति सः जानाति कियत् कष्टम् अस्ति इति, खलु। एवं प्रत्येकस्मात् क्रीडाविधिः अस्ति, यत् क्रीडया वयं सर्वं पाठयामः। क्रीडया सर्वं पाठयामः चेत् सर्वेपि विश्वे क्रीडन्तः एव भवन्ति, खलु। न पठेत् खलु। अर्थात् अस्माकम् अध्यापनं यदा प्राथमिककक्षायाम् अस्ति तदानीं सुलभं, परन्तु यदा वर्धते तदानीं क्रीडापद्धतिः स्वीकर्तुं न शक्यते। अतः किमागतं लेक्चर्, यथा वयं वदामः बोधनपद्धतिः आगता। तत्र बोधनपद्धत्यां किम् आगतम्, एकं सिलेबस् भवेत्, तत् एव छात्र अध्यापकः पाठयेत्, तत् एव शिष्यः अधीतेत्, तत् अध्ययनं करोति चेत् एव एषः उत्तमः विद्यावान् इति वदामः। यत् निश्चितं तत् पठति, अर्थात् गुरूपशिष्यात् अध्येतुं शास्त्रं मन्दधियोऽप्यलम्। यः मन्दबुद्धिः अस्ति तथापि सः यदि सद्विद्यालयं गच्छति, कोचिङ्ग् सन्ति खलु, इदानीं किं कुर्वन्ति, तत्र एतदेव कुर्वन्ति। अस्माकं शास्त्रेषु पूर्वमेव लिखितमस्ति, गुरूपदेशात् अध्येतुं शास्त्रं मन्दधियोऽप्यलं, शास्त्रस्य अध्ययनं कर्तव्यं। यः मन्दबुद्धिः अस्ति सः अपि प्रतिदिनं इति वदति चेत् सः तदेव वदति, अर्थात् अधीतस्य वमनं करोति चेत् तस्य अध्ययनं भवति। तदर्थं कालांशः निर्धारितः अस्ति, तदर्थं पाठ्यबिन्दवः निर्धारिताः सन्ति, कालांशे एव पाठ्यबिन्दवः अध्येतव्याः सन्ति। एतादृशे पद्धत्यां वयं जीवामः। अत्रापि किञ्चित् शिक्षकस्य स्वातन्त्र्यम् आसीत्, परन्तु आधुनिककाले कीदृशविद्याशिक्षापद्धतिः अस्ति नाम छात्रकेन्द्रितपद्धतिः अस्ति। अत्र अध्यापकः यदिच्छति तत् न पाठनीयम्। अहं बहु वेदान्तसारं पठितवान्, वेदान्तपरिभाषां जानामि, न पाठनीयं, तस्य आवश्यकता नास्ति। अहं नैषधं पठितवान्, माघकाव्यं पठितवान्, माघे मेघे गतं वयः, न पाठनीयम्। अत्र लघु कविता अस्ति, कवितां पाठयतु, लघुपाठः अस्ति, पाठं पाठयतु। एतस्य कविता पाठार्थं कालांशद्वयमस्ति, पाठस्य पठनार्थं कालांशत्रयमस्ति, सर्वं निर्धारितमस्ति। वयं तु केवलं यथा वदामः खलु, कि यदा दीयते तदानीम् अलार्म् भवति, तदानीम् अस्मिन् समये एतत् पाठितम् उत्तमः शिक्षकः, अरे फेब्रवरी मासः पाठ्यं न समाप्तः, कीदृशः शिक्षकः इति दूषयन्ति। अर्थात् समये यः कार्यं करोति सः उत्तमः भवति, अर्थात् उत्तममौल्यानि पाठयति वा इति चेत् मौल्यार्थम् आवश्यकता नास्ति, परन्तु अस्माभिः संस्कृतशिक्षकैः एतत् न विस्मर्तव्यम्। अस्माकं मूलस्तम्भः अस्ति मूल्यं, यत्किञ्चित् पाठयामः तत्रापि वयं मूल्यानि पाठयामः, तदानीम् एव वयं छात्राणां मनस्सु सुस्थिताः भविष्यामः। विशेषरूपेण अत्र बहूनाम् अस्माकं संस्कृतशिक्षकाणां कदाचित् किञ्चित् क्लैष्ट्यम् अनुभूयते, यत् संस्कृतभाषा अतीव विभिन्ना भाषा अस्ति, स्वतन्त्रा भाषा अस्ति। एतत् अस्माभिः सर्वैः ज्ञातव्यम्। अत्र निबन्धनं नास्ति, संस्कृतभाषायां किमपि निबन्धनं नास्ति। विश्वे अतीव स्वतन्त्रभाषा नाम संस्कृतभाषा अस्ति। यतः रामः वनं गच्छति इति वदामः चेदपि शुद्धं, वनं गच्छति रामः इति वदामः चेदपि शुद्धं, गच्छति रामः वनं यथेष्टं किमपि वदतु तदर्थमेव वदामः। संस्कृते अशुद्धं किमपि नास्ति, परन्तु वयम् अशुद्धं पश्यामः। अर्थात् दोषः अस्मासु अस्ति, अस्माकं मनस्सु अस्ति। तदर्थम् एव यथा वयं ज्ञातुम् इच्छामः तदेव वदति चेत् वयं शृणुमः। वयं सर्वे
इदानीं दूरदर्शने बहूनि विज्ञापनानि आगच्छन्ति, परन्तु यत् अस्माकं कृते आवश्यकं तदेव पश्यामः। शाटिका आवश्यकी चेत् शाटिकायाः विज्ञापनम् एव पश्यामः, यानम् आवश्यकं चेत् यानस्यैव विज्ञापनं पश्यामः। अर्थात् वयं तदेव अध्ययनं कुर्मः यत् अस्माकम् आवश्यकता अस्ति। तत् बोधयति आर्टिफिशियल् कृत्रिमज्ञानमन्तः। आर्टिफिशियल् इंटेलिजेंस सर्वे जानन्ति, सर्वेपि रील्स् पश्यन्ति। एकं यत् रील्स् भवन्तः इच्छन्ति तदेव आगच्छति। अहं रत्नगिरिं गच्छामि, अरे रत्नगिरि रील्स् एव आगच्छति। कथम् एषः जानाति अहं रत्नगिरिं गच्छामि? एकं पश्यामि चेत् दशाधिकरत्नगिरि अत्र आर्यवार्यं बीच् अस्ति, पुले अस्ति, गच्छ मां प्रेरयति प्रतिदिनं। कथम् एषः जानाति? कृत्रिमबुद्धिमत्ता अस्ति। सः जानाति अहं किम् इच्छामि। वयमपि तादृशाः एव भवेमः। किम् इच्छति अस्माकं छात्रः तत् विज्ञाय पाठयामः। कक्षायां सर्वेपि श्रोतुं न इच्छन्ति, यत् इच्छन्ति तत् श्रावयामः। प्रथमं गच्छामः। अद्य शुक्रवासरः अस्ति, महालक्ष्मीवासरः अस्ति, मम गृहे माता पूजां कृतवती, आगच्छति। ओ गृहे अस्ति वा? कक्षाम् आगच्छति। कक्षाम् आह्वयामः। अद्य संस्कृतं पठामः। महालक्ष्मीवासरः गृहे भवतु, संस्कृतं पठामः। अर्थात् आकर्षणं कुर्मः। सम्बोधना विभक्तिः किमर्थमस्ति? हे राम, आकर्षितं भवति। अन्यत्र पश्यन् भवति, सः अत्र पश्यति। आकर्षणं कुर्मः। AI तन्त्रज्ञानं वयं पश्यामः। सः किम् इच्छति, अर्थात् सः किम् इच्छति इति ज्ञात्वा पाठयामः। वयं यत् जानीमः तत् पाठयामश्चेत् कदाचित् न भवति, परन्तु अस्माभिः अपि किं पाठनीयम् इति केनापि अस्मभ्यमपि कथितम् अस्ति। तत्सर्वम् अस्माभिः ज्ञातव्यम्। तत्र विशेषरूपेण अहं किं कथयामि नाम, संस्कृतभाषा अतीव स्वतन्त्रा भाषा अस्ति। तस्मात् संस्कृतकवयः यथेच्छं श्लोकान् लिखितवन्तः खलु। भवन्तः सर्वे जानन्ति, महाभारते 1,00,000 श्लोकाः सन्ति, रामायणे 60,000 श्लोकाः सन्ति। अर्थात् अस्माकं कृते कष्टकरं नाम श्लोकस्य पठनमेव भवति, परन्तु तेभ्यः श्लोकरचना अतीव सुलभा आसीत्। इदानीम् अत्र कष्टं नाम किं नाम, प्रथमं यदा श्लोकं स्वीकुर्मः आनन्देन श्लोकं पठामः। केचन अतीव उत्तमाः शिक्षकाः स्मः, तत्र व्याकरणांशान् जानीमः। साम्प्रतिके गतसप्ताहे अहम् एकस्य बन्धोः गृहं प्रति गतवान्। तस्य षष्टिपूर्तिः आसीत्। भवन्तः जानन्ति, 60 पुनः विवाहं करोति। तस्य अतीव श्रद्धा भक्तिः आसीत्। आदिनं पूजादिकं कृतवान्। आरम्भे एव फलकं स्थापितवान्। स्वागतं सर्वेभ्यः षष्ठाब्दिकार्यक्रमः इति सर्वं मनोहरम् आसीत्। अहम् उक्तवान्, पश्यतु, भवान् संस्कृतं पठितवान् वा? न पठितवान्। कन्नडं पठितवान्? न कन्नडं पठितवान्। कन्नड व्याकरणं पठितवान् वा? व्याकरणं न पठितवान्। भवतः व्याकरणस्य ज्ञानं नास्ति, अतः भवता 54 वर्षाणि भुक्तानि। अर्थात् तस्य कार्यक्रमः आसीत् 60 अधिकं अब्धिः। किं भवति? यण् सन्धिः। 60 यण् सन्धिः भवति। सः तत्र सवर्णदीर्घसन्धिं कृतवान्। 6 अधिकम् अब्धिः, 6 षड्वर्षस्य सम्भ्रमं करोति सः। वस्तुतः 60 वर्षाणां सम्भ्रमः अस्ति, परन्तु सः 6 वर्षस्य सम्भ्रमं करोति। षष्ठाब्दिः इति लिखति। अर्थात् यदि व्याकरणं न जानीमः तदानीं श्लोकस्य आशयं वक्तुं न शक्नुमः। अन्यः अपि एकः श्लोकः स्मर्यते। पानीयं पातुमिच्छामि, पानीयं पातुमिच्छामि, त्वत्तः कमललोचने, त्वत्तः कमललोचने पानीयं पातुमिच्छामि। यदि दास्यसि नेच्छामि, यदि दास्यसि नेच्छामि,
नो दास्यसि चेत् पिबाम्यहम्। कः अर्थः? यदि दास्यसि, इफ यू गिव आई विल नॉट ड्रिंक। यदि ददासि न इच्छामि, नो ददामि, पानीयं तु पातुमिच्छामि। अत्र व्याकरणं यदि जानाति सः अर्थं जानाति। यदि व्याकरणं न ज्ञायते अर्थः अपि न ज्ञायते। अर्थात् दास्यसि, दा धातोः लृट् लकारः नास्ति। दासी असि, दासी असि नेच्छामि। यदि दासी इव मह्यं यदि जलं ददासि न इच्छामि। दासी मा भव, मम मनसः राणी भव इति वदति सः। अर्थात् दासीरूपेण यदि जलं ददासि तर्हि न इच्छामि। यदि मम साम्राज्ञी, हृदय साम्राज्ञी भव तदानीम् अहं जलं पिबामि। यदि दास्यसि नेच्छामि, नो दास्यसि चेत्, न दासी असि चेत् पिबाम्यहम्। एवं व्याकरणस्य ज्ञानं श्लोकवचने अतीव मुख्यं भवति। अत्र अन्वयः, अनुनयः, अन्वयः भवति। श्लोकस्य अन्वयः, अन्वयकरणे बहवः वयं काठिन्यम् अनुभवामः। यथा मया पूर्वमेव उक्तं, संस्कृतभाषा अतीव स्वतन्त्रभाषा। यत्किमपि पदं यत्र कुत्रापि प्रयोक्तुं शक्यते। एतत् अस्माकं कवयः सम्यक् जानन्ति, तेषां बुद्धिमत्तां प्रदर्शयन्त्येव। वयं तु किञ्चित् नाह कष्टम् अनुभवामः। एतदर्थम् एकम् उपायं जानीमः। अत्र कष्टं नाम किं नाम अस्माकं बुद्धिः एव। यथा मया उक्तं, यत्किमपि पाठयन्तु, परन्तु वयं यद् इच्छामः तदेव पठामः। चलनचित्रं घण्टात्रयं भवति, परन्तु बालकः केवलं फैटिङ्ग् एव इच्छति। फैटिङ्ग् सम्यक् अस्ति, चलनचित्रम् उत्तममस्ति इति खलु। महिलाः यत्र एमोशनल् भवति सम्यक् अस्ति नाम, अर्थात् भिन्नरुचिः लोकः इति कालिदासः उक्तवान्। पिता वदति, यदि तस्य पुत्री विवाहार्थमस्ति चेत् तादृशः कियत् सुन्दरम् अस्ति चलनचित्रं, सः सुखं भवति। यस्य यदिच्छति तत्र यदि भवति चेत् तत्, परन्तु चलनचित्रे एकमेव प्रदर्शयितुं न शक्यते, सः सर्वं प्रदर्शयति। एवं कविः अपि सर्वाणि पदानि प्रयोगं, सर्वेषां पदानां प्रयोगं करोति, परन्तु वयं न अवगच्छामः। किमर्थं? तत्र क्रमः नास्ति। क्रमं कविः न जानाति, अस्माकं बुद्धिः जानाति। अस्माकं बुद्ध्यनुसारेण वयम् अनुवादं अन्वयं सम्पादयामः। अनुनयः अर्थात् संस्कृतस्य वाक्यरचनाकौशलं किमस्ति? अर्थात् कर्तृपदं, कर्मपदं, क्रियापदं च भवेत्। यदा अर्थात् सर्वदा कर्तृपदं प्रथमं, तदनन्तरं कर्मपदम्, अन्ते क्रियापदं भवेत्। यदा एतादृशं तेषां पदानां विन्यासं स्वीकृत्य वयं क्रमबद्धरीत्या यदि पदानि स्थापयामः, अर्थात् तत्रापि विशेषणं प्रथमं भवेत्, विशेष्यं तदनन्तरं भवेत्। एवमेव कर्मपदस्यापि यदि विशेषणम् अस्ति, विशेषणं प्रथमं भवेत्, मध्ये मध्ये अव्ययानि भवेयुः। क्रियापदं तु सर्वदा अन्ते स्यात्। यद् एतादृशं वयं जानीमः तदानीम् अन्वयकरणे काठिन्यं न भवति। एवमेव नाट्यांशस्य अध्यापने इदानीम् अपि आधुनिकाः छात्राः नाट्यपठने उत्सुकाः न सन्ति। श्रीमन् भवान् अद्यापि रामस्यैव कथां वदति, लक्ष्मणस्यैव कथां वदति, इदानीं कालः परिवर्तितः, किञ्चित् नूतनं वदतु इति। तदानीम् अहं वदामि, भवता गृहे के सन्ति? मम गृहे भवतः पिता कीदृशः, तस्य वर्णनं करोतु। पितरि कं गुणं भवान् इच्छति? मम पिता एतादृशं, मम पितामहस्य वचनं, सः एव रामः अस्ति, तस्य कथां श्रोतुम् इच्छति वा? अर्थात् रिलेटिव्, अर्थात् तस्य सन्निवेशं यदा वयम् आनयामः तदानीं सर्वेपि वयं सम्मिलिताः भवामः। तस्मात् एव तादृशस्य अध्यापनसमये वयम् अस्माकम् अपि न, यथा महोदयैः उक्तं, छुरिकायाः तीक्ष्णता न नष्टा भवेत्। वयं चिन्तयामः, बहुवर्षेभ्यः पाठितवान्,
अद्यापि अस्माभिः एवं चिन्तनीयम्। मम वयः 50 वर्षः नाम यदि अहम् 8मी कक्षायां पाठयामि तदानीं तत्र 12 वर्षीयः स्थितः भवति। अस्माभिः एवमेव चिन्तनीयम्, अहं 12 वर्षीयः, मम समीपे 32 वर्षाणाम् अनुभवः अस्ति। तदर्थमेव सर्वत्र पश्यन्तु, अध्यापकाः अतीव सन्तुष्टाः भवन्ति। पश्यतु, तेषां मुखेषु आनन्दं पश्यन्तु, यतः ते अध्यापकः प्रत्येकस्मिन् अवधौ जीवति। सः न केवलं कार्यं करोति, सः जीवति। यः कक्षायां जीवति सः एव शिक्षकः, उत्तमः शिक्षकः भविष्यति। वयं सर्वे संस्कृतशिक्षकाः सुसंस्कृतरूपेण कक्षायां जीवामः, वयमपि जीवामः, संस्कृतम् अपि जीवति, छात्राः अपि सुशिक्षिताः भविष्यन्ति। एवम् उक्त्वा मम वचनेभ्यः विरामं स्वीकरोमि। धन्यवादः सर्वेभ्यः। धन्यवाद महोदय। अद्य अस्माकं समक्षं संस्कृत अध्यापनपद्धतिविषयकं यत् प्रस्तुतं तस्य कृते अहं हृदयङ्गं धन्यवादः ज्ञापयामि। अध्यापनस्य नूतनः उपायः सुलभः पद्धतयः च स्पष्टतया निरूपितः। एतादृशं मार्गदर्शनं अत्यन्तम् उपयोगी भविष्यति। एकवारम् अहं श्री के.जी. महेशमहोदयस्य प्रति धन्यवादं व्याहरामि। प्रश्नाः सन्ति वा? प्रश्नः अस्ति? कोऽपि प्रश्नः अस्ति वा? अर्थात् श्लोकम् अध्यापने कष्टमयं, गद्य अध्यापने कष्टं किमपि अस्ति चेत्, नाट्याध्यापने, व्याकरणाध्यापने किमपि कष्टमस्ति चेत् भवन्तः प्रष्टुम् अर्हन्ति। यथा अहम् एकम् उदाहरणं ददामि। अहम् एकवारं कक्षायां गतवान्। तदानीं फिसिक्स् अध्यापकः पाठयित्वा गतः आसीत्। तस्य सम्बन्धः संस्कृतेन कथं भवेत्? तदानीम् अहम् उक्तवान्, संस्कृते एतदर्थम् एकं सूत्रमस्ति, नोर्णः इति संस्कृतसूत्रं। सर्वे आश्चर्यचकिताः, कथं फिसिक्स् कुत्र संस्कृतं कुत्र इति। नोर्णः अर्थात् यत्र रेफः शकारः भवति तत्र नकारस्य स्थाने नकारः प्रयुज्यते। रामेण अत्र रेफः अस्ति, तस्मात् र वर्णः रेफात् ण इति जातं। भीमेन इत्यत्र नकारः एव अस्ति, तत्र रुराश नास्ति इति। तदनन्तरं तत्रापि पुनः अहम् अग्रे उक्तवान्, तत्र पुनः सह्यव्यवधानानि असह्यव्यवधानानि च सन्ति। अर्थात् अस्माकं तवर्गः टवर्गः एतानि असह्यव्यवधानानि। रत्नेन इत्यत्र रेफः अस्ति, तथापि न भवति। कथम् इति चेत् तत्र फिसिक्स् मध्ये यदा मध्ये काष्ठं स्थाप्यते चेत् तत्र विद्युतः प्रसारः यथा न भवति, रत्नेन इत्यत्र तकारस्य आगमः आगतः, तस्मात् विद्युत् प्रवाहः न भवति। संस्कृते फिसिक्स् अस्ति, पश्यन्तु। एवम् एतादृश उदाहरणानि भवतां जीवने बहूनि आगतानि स्युः। मम अवकाशः अस्ति, अतः अहं वदामि, भवतः प्रत्येकस्य अपि कक्षायाम् एतादृश अनुभवानि भवन्ति एव। सर्वेषाम् अनुभवः वर्धतु, सर्वेषां क्षमता वर्धतु, सर्वेषां शुभं भवतु। धन्यवादः। भोजनं।